स्वरूपिणी स्वरूपिणि चण्डी चण्डी परदेवताय परदेवताय इदं न मम इदं न मम। विष्णु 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 सचयादवै नमो नमः। भवे भवे नागो स्वाहा भगवन्ताय स्वाहा। रामदेवाय नमः। ज्येष्ठाय नमः। श्रेष्ठाय नमः। रुद्राय नमः। कालाय नमः। फलविघ्नाय नमः। फलविघ्नाय बलाय नमः। बलप्रबलाय नमः। सर्वभूतनमः स्वाहा। अघोरेभ्यो अघोरेभ्यो अघोरवृन्देभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते स्वरूपेभ्यः स्वाहा। तत्पुरुषाय मे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् स्वाहा। ईशानविद्यानामीष्ट सर्वभूतानां ब्रह्माधिपति ब्रह्माधिपति ब्रह्मा शिवो मे सदा शिवं स्वाहा। ॐ ह्रीं स्फुर स्फुर पुष्पर पुष्पर घोर घोर तद्रूप तद्रूप चल चल पुष्पर पुष्पर कः कः मम मम वन्दे वन्दे गदे गदे अघोरास्त्राय पर स्वाहा स्वाहा। ॐ महामृगोशासने चतुसहस्रमोदने महाभैरवी ज्वल ज्वल ज्वालायुते करालोदने प्रत्यङ्गरे ह्रीं श्रों ॐ नमो नारायणाय गुरुणि सूर्यादित्यो सहस्राक्षाय ॐ पर स्वाहा स्वाहा। प्रत्यङ्गरा प्रदेवताय नमः। ॐ ऐं ॐ ऐं ॐ नमः भगवते वार्ताले वार्ताले वाराहि वाराहि वराहमुखी वराहमुखी ऐं ॐ ऐं वन्देन्द्र महा वन्देन्द्र महा जम्बे जम्बे महा मोहे मोहे महा सर्वे सर्वे महा ऐं ॐ ऐं सर्वदुष्टवरिष्ठानां सर्वेषां सर्वाक्षक्षमकगतिपस्तम्भन शीघ्रं वस्येन्द्र गुरो ऐं ॐ ऐं टह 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 वस्त्राय पर स्वाहा स्वाहा। वाराहि प्रदेवताय नमः। ॐ ह्रीं ॐ वटकाय पुत्राय गुरुके ॐ ह्रीं स्वाहा स्वाहा। वटुभैरवाय नमः। ॐ ह्रीं ॐ वटकाय पुत्राय गुरुके ॐ ह्रीं स्वाहा स्वाहा। वटुभैरवाय नमः। ॐ ह्रीं ॐ वटकाय पुत्राय गुरुके ॐ ह्रीं स्वाहा स्वाहा। वटुभैरवाय नमः। ॐ ह्रीं ॐ वटकाय पुत्राय गुरुके ॐ ह्रीं स्वाहा स्वाहा। वटुभैरवाय नमः। ॐ ह्रीं ॐ वटकाय पुत्राय गुरुके ॐ ह्रीं स्वाहा स्वाहा। भैरवाय नमः। हरि ओम सूर्यास्त प्राप्ति सूर्य होमाचकारे सूर्य होम प्रवक्ष्यामि यजमानस्य आत्मविरोशान्ते स्वाहा। आगुष्टेन स्वात्मान वेशनम।